अदौ प्रीति नाम तव कापि कल्पना स्त्रीति नाम तव कापि कल्पना प्रीतिरूपमपि तादृशी च धी प्रीतिरूपमपि तादृशी च धीः वस्तुतस्त्वमसि विश्वविग्रह वस्तुतस्त्वमसि विश्वविग्रहा तत्परा च चितिरेव शाङ्करी तत्परा च चितिरेव शाङ्करी विश्वविग्रह स्थितिरेव शक्तेः स्वरूपम् इति वक्तुम् उपक्रमते। स्त्रीति नाम कापि कल्पना स्त्रीति रूपमपि तादृशी च धी। यदि स्त्री और पुरुषः स्त्री रूपं चिन्तयेत् देवी पुंरूपं वा विचिन्तयेत् अथवा निष्कलं ध्यायेत् सच्चिदानन्दलक्षणा लक्षणम् इति उक्त्या स्त्रीति लाभ यदि स्त्री इति कल्पना भगवत्यां भगवत्याः स्त्री रूपत्वं कल्पना आदौ क्व आयाति बुद्धौ आयाति न वा आयाति स्वामी ये स्त्री युक्ते सति भगवत्याः स्त्री रूपं स्फुरति तो तादृशी तादृशं रूपं स्त्री रूपमपि तादृशी च धीः वस्तुतस्त्वमसि विश्वविग्रह विश्वं नाम षट्त्रिंशत् तत्त्वात्मिका भगवती वर्तते। तेषु बुद्धितत्वे यत् भगवत्याः स्वरूपम् आयाति बुद्धितत्वे यादृशं स्वरूपं स्फुरति तो तस्यापि विश्वे अंतर्भावात् तत्परा च स्थितिरेव शाङ्करी। तत्परा विश्वविग्रहात्मिका भगवती एव और विश्वातीता भी भगवती एव। तत्परा नाम विश्वातीता भगवती शाङ्करी चितिरेव अर्थात विश्वविग्रह विश्वातीता विश्वोत्तीर्णा भगवती एव भवति। तस्मिन् विश्वे अंतर्भूते बुद्धितत्वे स्त्री इत्यादि उक्ते सति स्त्री रूपं स्फुरति। बालरविद्युतमिन्दु किरीटां तुंगकुचां नयनत्रये युक्तां ये देवी रूपं स्फुरति तद् तादृशी एव बुद्धिः जायते। अत एव भगवत्याः विश्वविग्रहं नाम षट्त्रिंशत् तत्त्वात्मकम्। प्रथमे श्लोके किं प्रोक्तं प्रथमे भागे षडध्वपितरौ श्रये षडध्वपितरौ षडध्वप्रपञ्चस्य उत्पत्तिः याभ्यां भवति तौ श्रये तत्परा च स्थितिरेव शाङ्करी। अथ इदानीं द्वितीयचतुर्थयोः पादयोः शक्ति तृतीयपञ्चमयोः पादयोः शिवः स्थितः यदि तथ्यं प्रकटयन् शक्तिं सुतुमुखेन भवति। त्वं चतुर्थपदवर्तिनि शिवे त्वं चतुर्थपदवर्तिनी शिवे यद्वितीयमपि तत्पदं स्थिता यद्वितीयमपि तत्पदं स्थिता योऽपि पञ्चमपदाश्रितः शिवे योऽपि पञ्चमपदाश्रितः शिवे यस्तृतीयमपि तत्पदं स्थितः। यस्तृतीयमपि तत्पदं स्थितः अब पदम इत्यनेन किम् अभिप्रेतं जागृतादि अवस्थाः। चतुर्थ पदवर्तिनी चतुर्थ पदम किम चतुर्थम पदम सुषुप्तिः। तो त्वं हे शिवे त्वं चतुर्थ पदवर्तिनी चतुर्थे सुषुप्ति अवस्थापन्ना स्वयं सुषुप्ति अवस्था स्वयं प्रसुप्ता नहीं किंतु सुषुप्ति अवस्थायाः अभिमानी भूत्वा सुषुप्ति अवस्थात्मिका भगवती चतुर्थ पदवर्तिनी यद्वितीयमपि तत्पदं स्थिता। तो भगवती द्वितीय पदे अर्थात स्वप्नावस्थायाम् अपि एवमेव स्थिता भवति। योऽपि पंचम पदाश्रितः शिवे नहीं चतुर्थ पदम भवति तुरीय पदम चतुर्थ पदम तुरीय पदम द्वितीय पदम तो स्वप्नावस्था पंचम पदम तुरीयातीत अवस्था तृतीय पदम सुषुप्ति पदम सुषुप्ति अवस्था पंचम पदे तृतीय पदे अर्थात तुरीयातीत अवस्थायां सुषुप्ति अवस्थायां भवति योऽपि तत्पंचम पदाश्रितः शिवे यत् तृतीयमपि तत्पदं स्थितः तृतीयमपि तत्पद स्थितः शिवः और तृतीय पदे स्थितः अर्थात पंचम पदः तुरीयातीत अवस्था और सुषुप्ति अवस्था इत्यनयोः समन्वयः भवति। पंचम पदस्य तृतीय सुषुप्ति तुरीयातीतयोः समन्वयः चतुर्थ तुरीयस्य
स्वप्नावस्था अवस्थया समन्वयः क्रियते। तो हे शिवे अशिवापये यद्वितीयं पदं स्वप्नाख्यं सदपि तत्रापि स्थिता चतुर्थपदवर्तिनी तुरीयपदगामिनी असि। तो यह देवी भागवतस्य प्रसंगा आगता। देवी भागवतस्य अष्टमे अध्याये देवी गीतायां किं लिखितं प्रातः कृत्ये कुण्डलिन्याः जागरणावसरे कुण्डलिनी अवस्थात्रयात्मिका वर्तते। अस्ति त्रिवलयाकृतिः कुण्डलिनी भवति जागृत स्वप्न सुषुप्त्यवस्था और सार्धत्रिवलयाकृति तत्र अर्धबलयः भवति तुरीयावस्था। तो यावत् कुण्डलिनी स्वपिति तावत् जागृदादि अवस्थासु तस्य प्रसरः भवति। और यदानीं कुण्डलिनी जागर्ति तदानीं जागृत स्वप्न सुषुप्ति इत्यादीनां विलयः भवति तुर्याम् और तदनन्तरं सहस्रारी तुर्यातीत शिवं सम्प्राप्य भगवती शिवेन ऐक्यं प्राप्नोति। तो एवं चतुर्थपदस्थित्यभावे पंचमे स्थायितया स्थातुम् अनहरत्वात् इति भावः चित्प्रकाशपदे स्वातन्त्र्यरूपविमर्शाभावात्। चित्प्रकाशे तत्र चित्प्रकाश यत्किमपि चित्प्रकाशः तत्र स्वप्रकाशात्म संविदाकारतया अवस्थितिर्भवति। तत्र स्वातन्त्र्यरूपविमर्शाभावात् तत्र स्वातन्त्र्यरूपविमर्शाभावः स्वपरावभासकत्वाभावात् स्वातन्त्र्यरूपस्य विमर्शः न भवति। स्थायित्वेन अनवस्थानं दुष्टकम् इति उच्चपदस्थितापि न तोषाय इति भावः। दुष्टकम् इति उच्चपदस्थापि उच्चपदस्थितापि न तोषाय तत्र भगवती सन्तुष्टा न भवति निष्प्रकाशपदे। अतएव ततः अवरोह अपि भवति। श्रवणम्। जी स्वामी जी। अथानन्तरं शक्तेः प्रथमादि तृतीयान्तं ततस्तेन सह चतुर्थ्यादि पंचमपदाक्रमणं क्रमप्राप्ततया समुचितम् इति तत्प्रकर्षम् उद्भावयन् स्तुतिमुखेन स्तौति। यत्पदं प्रथममेतदुत्तरे यत्पद प्रथममेतदुत्तरे यत्पदं प्रथममेतदुत्तरे यत्पदं प्रथममेतदुत्तरे तत्परे तदपि तुर्यगामिनी तत्परे तदपि तुर्यगामिनी त्वं तुरीयतनुरा हृदत्रिका त्वं तुरीयतनुराः तत्त्रिका पंचमं विशसि पूरितत्रिकम्। पञ्चमं विशसि पूरितत्त्रिकम्। त्रिकम् जागृत स्वप्न सुषुप्तीनां त्रिकम्। यत्पदं प्रथमम् एतदुत्तरे तत्परे तदपि तुरीयगामिनी। पुरा अस्मिन् श्लोके प्रोक्तं योऽपि पञ्चमपदाश्रितः शिवे तृतीयमपि तत्पदं स्थिता तत्र भवान् भवती न परितुष्यमानाः तत्र उच्चपदस्थितापि भगवती तत्र सन्तोषं न भजति। अतएव ततः अवरोहः भवति। और द्वितीयः प्रथमादि तृतीयान्तं ततस्तेन सह चतुर्थादि पंचमपदाक्रमणं कर्मप्राप्ततया समुचितं। तो दिव्याः तत्र अपरितुष्यमाना भगवती किं करोति प्रथमादि जागृतं जागृतावस्था स्वप्नावस्था और सुषुप्ति अवस्थायां तत्र येन सह स्वस्मिन् प्रविलाप्य चतुर्थी तुरीयावस्थायां सा तु लयं भजति। किन्तु सुषुप्ति अवस्थायाम् अत्र लयः भवति पंचमावस्थायां ततः पुनः व्युत्थानं न भवति। तर्ह्येव तथापि तद्वत् पंचकृत्यानि करोति बीजावस्थापन प्रविलापन तत्स्थानी इति प्रतिविज्ञाहृदये लिखितं वर्तते। प्रतिविज्ञाहृदये प्रथमादि तृतीयान्तं चतुर्थादि पंचमान्तं चतुर्थे भवति बीजावस्थापनम्। बीजावस्थापनं भावि सृष्टेः बीजं भावि विश्वस्य बीजं चतुर्थे तुरीयावस्थायां भवति। बीजरूपेण सम्पूर्णं विश्वप्रपञ्चं निगृहीतं भवति। ततः पुनः अस्य प्ररोहः भवति। किन्तु पंचमे पदे भवति प्रविलापन तत्स्थानी। प्रविलापनम् सम्पूर्णं जागृत स्वप्न सुषुप्ति त्रयाणां
इति अवस्थात्रयाणां भवति भगवत्यां प्रविलापनं, भगवती स्वयं चतुर्थेन ऐक्यं प्राप्ता और पंचमे तुरीयातीत पदे क्रमशः अवतिष्ठति और तुरीयातीत पदे स्थितायाः भगवत्या पुनः वित्थानं न भवति। तो एतत् प्रथम एतदुत्तरे पदे यत्पदं तत्परे तदपि तुरीयगामिनी। भगवत्या सदैव तुरीयावस्थायाम् एव विश्रान्तिर्भवति। जागृतादिषु अन्तत्र गौडपादकारिकायां किं प्रोक्तम्? अन्यथा गृह्णतः स्वप्नः निद्रा तत्त्वमजानतः विपर्यासे तयो क्षीणे तुरीयं पदमश्नुते। अत्र स्वप्न इत्यनेन जागृत अवस्थायाः विग्रहणं भवति। यतो हि उभयत्र किं भवति? अन्यथा ग्रहणम्, आत्मव्यतिरिक्तवस्तूनां ग्रहणं भवति। अतएव अन्यथा गृह्णतः स्वप्नम निद्रा तत्त्वमजानतः। कारणावस्थायां सुषुप्त्यवस्थायां स्वपरावभासकत्वाभावात् तत्रापि भगवत्या स्थितिः तत्रापि विश्रान्तिर्न भवति। तुरीयावस्थायां भवति नात्मानं न पराश्चैव न सत्यं चापि नानृतं तुरीयः किंचन संवेत्ति प्राज्ञः किंचन संवेति तुरीयः सत् सर्वदृक्। सुषुप्त्यवस्थायाम् आत्मानं न जानाति, पराश्च न जानाति। तो अग्रहण अन्यथा ग्रहण इत्यत्र अपरितुष्यमाना भगवती चित्शक्तिरूपिणी पराम्बा तुरीयगामिनी भवति। त्वं तुरीयतनुराहतत्रिका। तुरीयतनुः, तो तुरीय भगवत्याः स्वरूपम् एव तुरीयात्मकं भवति। यतो हि जागृतावस्थां स्वप्नावस्थां सुषुप्त्यवस्थां स्वस्मिन् प्रविलाप्य वर्तमानाः। अतएव भगवती तुरीयावस्था तः ऐकात्म्यं तुरीय अवस्थया ऐकात्म्यं प्राप्ता। त्वं तुरीयतनुराहतत्रिका। जागृत स्वप्न सुषुप्ति त्रिकम आहृत स्वस्मिन् प्रविलाप्य त्वं तुरीय शरीरम् आसादयत् त्वया तुरीय शरीरम् आसाद्यते। और पंचमं विशसि पूरी तत्त्रिकम। त्रिकम व्याप्य पंचमीम अवस्थाम अर्थात तुरीयातीत अवस्थाम विशसि। तत्र एवं प्रोक्तम त्रिसृषु चतुर्थः तैलवदासीत्यम् आसीत्यः। चतुर्थस्य तुरीयस्य तु पूरितत्रिकं त्रिकं जागृत स्वप्न सुषुप्ति इत्यादीन् व्याप्नुवती भगवती पंचमम् अर्थात तुरीयातीताम् अवस्थां प्राप्नोति। तथा इदानीं शक्तिर्निराकारत्व साकारत्व निरूपण पूर्वकम् अखंड सच्चिदानंद पीठ रूपत्वम् अस्याः समर्थयन् स्तौति। शक्तेः उभयविधं रूपं भवति। मनसिजासु बहिप्रसरासु च तव चका किल नस्तुतिरंबिके सकल शब्दमयी किलते तनुः निखिल मूर्तिषु ते भवदन्वयो मनसिजासु बहिप्रसरासु च इति विचिन्त्य शिवे समिता शिवे जगद जातमयतन वशादिदं स्तुतिजपार्चन चिंतन वर्जिता न खलु काचन कालकलास्ति। कालस्य कला सूक्ष्मतमेषु भागे भागः कीदृशं नास्ति यत्र मया अनायास एव स्वरसतोपि भगवत्या स्तुति जपः चिन्तनम् अर्चनम् इत्यादिकं न भवति। तो इदानीं शक्तेः निराकार साकारत्व निरूपण पूर्वकम् अखंड सच्चिदानंद रूप पीठम् अस्याः समर्थयन् स्तौति। अम्बरेश्वरि निराकृतेस्तव अम्बरेश्वरि निराकृतेस्तव यजयते निखिल माधृतिस्त्वतः व्यज्यते निखिलमाकृतित्वतः सर्वदा स्फुरसि ज्ञेयमद्वया सर्वदा स्फुरसि येयमद्वया आनन्दचित्प्रसर पीठवर्तिनी। आनन्दचित्प्रसरपीठवर्तिनी। अस्य काव्यस्य अभिधानं किं? चिद्गगन तन्द्रिता। चिद्गगन अत्र चिद्गगनं चैतन्यम् अस्य ईश्वरी भवति अम्बरेश्वरी। हे अम्बरेश्वरी, हे का आकाशस्य चिदाकाशस्य अधिष्ठात्री भगवती। अम्बरेश्वरी निराकृति स्तव। तव निराकृति ही अत्र निराकरणं नास्ति।
निराकरणं निः आकृति निर्गता आकृति यस्मात् तादृश्याः तव निखिलम् आकृतिः तत्त्वतः व्यज्यते अवत्रवलोक्यताम् अम्बरेश्वरी चिदगगनस्य ईश्वरी सा कीदृशी अम्बरे तो रूपं न भवति वायुतत्वे रूपं न भवति तो अम्बरस्य ईश्वर्या ईश्वरी यतो हि भवति अम्बरस्य आकाशस्य चिदगगनस्य ईश्वरी अतएव भवति निराकृतिः अर्थात आकृतिवर्ज्या ये नील शीत वृष गौर इत्यादि वैचित्र्यं भवत्याः न भवति अम्बरेश्वरी निराकृतिः तव आकृतिः एव नास्ति अस्माकं क्रमे किं भवति दिव्याः दिव्याः रूपाणि सन्ति प्रथमं रूपं भवति व्योमेशी व्योमगा व्योमस्था व्योमचारिणी और पंचमं भवति पंचव्योमाम्बा त्रिविद्याक्रमे आराध्यन्ते आसां बीजमन्त्राणि अपि भवन्ति हकारः सकारः खकारः पकारः रकारः ऐकारः यत् उपनिषत् प्रक्रियाणां यत् व्यावहारिकं रूपं सहजतया अनुष्ठेयं रूपं फलतः अपि यत्र अनुरूपं फलं प्राप्यते तद्भवति आगमशास्त्रं तन्त्रशास्त्रं वा कथं भविष्यति सम्यक् ज्ञास्ते भवता न वा हे अम्बरेश्वरी अर्थात हे चतुर्धा विभज्य ये चतुष्प्रकारत्वं पुरा आगतम् एकवारं तो व्योमगांबा व्योमस्थांबा व्योमचारिण्या व्योमेश्वर्यंबा अत्र व्योमेश्वर्याः अत्र प्रसंगाः हे अम्बरेश्वरी भवति निराकृतिः अर्थात आकृतिवर्ज्या तो आकृतिवर्ज्या भवत्याः यत् रूपं व्यज्यते निखिलमाकृतिः स्वतः देखिए स्वतः भगवत्या कच्चित् आकृति इदानीं नावशिष्टा रूपतत्वे आकृतिः अपगता विद्यातत्वे अस्मिन् यानि किमपि विद्यातत्वे आकृतिः अपगता शान्तिकलायां स्पर्शः अपगतः इदानीं केवलं शब्दात्मिका भगवती अवशिष्टा अहमहम् इति रवात्मिका भगवती एव तत्र वर्तते यत् गगने और सा अहमहम् इति यः रवा यद्वा नादाकृतिः भगवत्या नादरूपेण ये हृदयाकाशे यद्वा विशुद्धिचक्रे आकाशे संसर्पन् या भगवती अनुभूयते तस्याः किमभूत् निखिलमाकृतिः स्वतः भगवत्या स्वयं स्वकीया आकृतिः तु वीता इदानीं यत्किमपि निखिलमूर्तिषु मे भवदनवयो मनसिजासु मनस्कल्पितासु अपि भवत्या एव अन्वयः और बहिःप्रसरासु च बहिःघटपटादिरूपेण यद्वा भगवत्या बहिः मंत्र यंत्र विग्रहादौ यत् रूपं स्फुरति तत्र सर्वत्र भगवत्याः एव व्याप्तिः अनुभूयते आदौ भक्तेन कस्मिंश्चित् मूर्तिविशेषे ध्यानं तत्र आसाद्यते तद्ध्यायमाना कुण्डलिनी यदानीम् उपरि गच्छति तदानीं मूलाधारे गन्धः गतः स्वादिष्ठाने रसः अपगतः और मणिपुरे रूपम् अपगतः और स्वाद अनाहते स्पर्शः अपगतः विशुद्धिचक्रे शब्दमात्रा अवशिष्टा यदानीं ततोपि सूक्ष्मतरा भगवती तत्र भगवत्यारोहः भवति तदनन्तरं भगवती किं करोति यत् किमपि रूपं वर्तते दृश्यते श्रूये यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते इति वा अन्तर्बहिष्ठ तत्सर्वं व्याप्य नारायणः स्थितः तस्य अभ्यन्तरे बाह्ये च भगवती सर्वरूपमयी जायते सर्वरूपमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं चन्द्यां वर्तते न वा वर्ते स्वामी चरण किं वर्तते सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं इदानीं भगवत्याः स्वकीयं रूपं नावशिष्यते तदानीं भगवती सर्वरूपमयी जायते यत् किमपि तत्र प्रपञ्चे यत् किमपि रूपजातं वर्तते तत्सर्वं भगवत्या एव रूपं भवति तस्मिन् अवस्थायां भगवत्याः
ये स्तवनम कृतम सर्वरूपमयी देवी सर्वम देवी मयम जगत निखिलमा व्यज्यते निखिलमाकृति स्वतः सर्वदा स्फुरसि ये यमद्वयानंदचित रसरपीठवर्तिनी। अब ये भगवत्याः कस्मिन् चिदंबरे चिराकाशे चिदगगने अवस्थितिः कादास्थितिः भवति किंतु स्वमहिम्नि स्वसंविदाकारतया अवस्थितिः भगवत्या सर्वदैव भवति। येयम् अद्वयानंद चित्प्रसर पीठे अद्वयानंद रूपे पीठे यद भगवत्याः स्वरूपं वर्तते तत् सर्वदा एव स्फुरसि तस्य तस्मिन् कादाचित् कत्वं न भवति तदैव अखंड सामरस्यापन्ना भगवती अखंड सामरस्यापन्ना भगवती सर्वदा स्फुरति तस्मिन् स्फुरणायां कादाचित् कत्वं व्यवहितत्वं न भवति। अच्छा ये अस्य अस्माभिः श्लोकस्य किं भावार्थः अत्र अनुदितम्। ए अम्बरेश्वरी चिदगगनेश्वरी निर्गता आकृतिः यस्याः तस्याः स्तवम् निखिलं सर्वमाकृतिः निखिलं सर्वमाकृतिस्तत्त्वादेव आकृतिः सत्त्वादेव व्यज्यते भास्यते ननु निराकृतेः तत्र निराकृतेः तस्याः कथं सर्वाकृतित्वम् इति चेत् कश्चित् केनचित् प्रत्याक्षिप्तं ये स्वयं भगवती निर्गुणा निराकारा जाता आकाशतत्त्वे भगवत्याः रूपं नावशिष्टं तो सा सर्वरूपत्वं कथं तस्याः सर्वरूपत्वं कथं भवति तत्र उच्यते महाकविना प्रोक्तं निखिल धर्म विरुद्ध धर्मस्याधिष्ठातायाः विरुद्ध धर्माणाम् अधिष्ठातार अधिष्ठातृत्वं भवति भगवत्या विरुद्ध धर्माणां तदैजति तन्नेजति तद्दूरे तदुवन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः एजरी कंपनार्थम गति अपि भवति तन्नैजति स्थितिरपि भवति तो गतिस्थित्योः तद्दूरे सन्निकटे दूरेऽपि वर्तते तो उभयोः अपि अधिष्ठातृत्वम् अधिष्ठानत्वं भगवत्या एव भवति तदन्तरस्य सर्वस्य तदु सर्वस्य सर्वस्यास्य बाह्यतः अभ्यन्तरे भी भगवती वर्तते और बाह्यतः भी वर्तते तो बाह्याभ्यंतर दूर निकट स्थिति गति इत्येषां विरुद्ध धर्माणाम् अधिष्ठातृत्वं भगवत्या वर्तते तो अस्य दिव्यतरशीर्षे आदौ एव प्रोक्तं त्वं विद्या अविद्या च अहं ब्रह्मा ब्रह्मणि वेदितव्ये केनचित् स्मर्यते सर्वे वै देवा देवी उपदस्तुः कासु त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मा ब्रह्मणि वेदितव्ये ब्रह्माप्यहम् अब्रह्माप्यहम् विद्याप्यहम् अविद्याप्यहम् विद्या अहम विद्या विद्ये वेदितव्ये समेषामेव विरुद्धधर्माणाम् अधिष्ठातृत्वं भगवत्या वर्तते अतएव भगवत्या निराकारत्वं साकारत्वम् अपि वर्तते किन्तु अत्र वैशिष्ट्यं किं निराकारत्वं भवति स्वतः भगवती निराकार रूपं तु मणिपूरचक्रे गतं नाहते स्पर्शतन्मात्रा गता आकाशे विशुद्धचक्रे केवलं शब्दतन्मात्ररूपेण भगवती अवशिष्टा ततोपि उपरि गत्वा भगवती सर्वात्मभावं प्राप्नोति यत् किमपि यत् किञ्चित् जगत् सर्वं पृथिव्यां यत् किमपि अवलोक्यते तत्सर्वं भगवत्याः एव रूपं भवति इति सर्वेषाम् एवं प्रत्ययोगिनः एवं अनुभूयते सर्वात्मभावं भगवती प्राप्नोति तो या एवं सर्वकर्तृत्व सर्वज्ञत्व सर्वज्ञातृत्व नित्यत्व पूर्णत्व व्यापकत्व इति पंचशक्ति निर्भरा पुरस्थितात्वम् अद्वयानंदचित प्रसरयोः पीठे वर्तते इति तथोक्ता अखंडानंदचित पूर्ण पीठ निवासिनी सर्वदा पूर्वोक्त उभयरूपेण स्फुरसि प्रकाशसे पुरा सर्वज्ञत्व सर्वकर्तृत्व और नित्यत्व पूर्णत्व व्यापकत्व सर्वज्ञत्वस्य ये पाठक्रमः जो पाठक्रमे कश्चित् व्यत्यासः वर्तते सर्वज्ञत्वं भवति ब्रह्मणा शक्ति नित्यतृप्तिर्भवति विष्णोः शक्तिः अनादिप्रबुद्ध भवति रुद्रस्य शक्तिः और ऐश्वर्यं स्वातंत्र्य शक्तिः भवति ईश्वरस्य नित्यमलुप्त दृक्ष्टा शक्तिधामता भवति सदाशिवस्य शक्तिः
एवं पंचपीठेषु वर्तमाना भवति पंचपीठेषु वर्तते तदनन्तरम् अद्वयानन्दचित्तप्रसरः चैतन्यस्य स्फुरणा यत्र भवति संवितशक्तेः स्फुरता यद्भवति तत् अद्वय आनन्दपीठे भवति अद्वयानन्दपीठे तत्र भवति आदौ भवति सर्वं खलिदं ब्रह्म तदनं भवति अहमेवेदं सर्वम् आत्मैवेदं सर्वम् अहमैवेदं सर्वादौ भवति आत्मैवेदं सर्वम् इति परोक्षः अहमैवेदं सर्वम् इति अपरोक्षः तो सर्वात्मभावं भगवत्याः तो पंचमे अद्वयानन्दपीठे यदानीं भगवती प्राप्नोति तदानीं सर्वानन्द अद्वयभावं भावः अस्याः स्पष्टतया प्रतिभाति आनन्दचिदघनायाः जलघनायास्तव सार्वकालिकस्फुरणेन सह निराकार साकार उभय रूपेण अभिव्यंजनम उचितमेव एवं भगवत्या साकार रूपत्वं निराकार रूपत्वं स्वतः निराकारा सती सा भगवती यत् किमपि पृथिव्याम् आकारः वर्तते मनसि जासु बहिःप्रसरासु च इति विचिन्त्य शिवे शमिता शिवे जगदजातमयस्मवशा यद्वा सर्वरूपमयी देवी देवीमयं जगत् अतोऽहं विष्णुरूपां तां नमामि परमेश्वरीम् एवं भगवत्याः सर्वात्मकत्वविग्रह सर्वाकृतित्वं भगवत्याः एवं सिद्ध्यते तो भगवत्याः निराकारत्वं साकारत्वं च युगपदेव भगवतः शिवस्य मुक्तसंसारदशवर्णनम् अधिकृत्य एतादृशभावना बोधदस्तुतिरवधूतसिद्धस्य ये कश्चित् अवधूतसिद्धेन अपि लिखितम् एकां बतच्युत समस्तभव प्रवृत्तिम् आहुर्विमुक्तिमिति शान्त समावस्थाम् इत्युद्भव प्रलयनीमपरावस्थाम् संसारिणीमिति वदन्ति तवैव सन्तः तत्पुरुषाः एकामेव अवस्थितिः तत्र स्वीकुर्वन्ति प्रसरदशायां किञ्चित् न्यूनतां नहि और विसरदशायाम् अधिकं न एकः महार्थमञ्जरीकारः महेश्वरानन्दनाथः एकः सिद्धः आसीत् तेन महार्थमञ्जरी नाम ग्रन्थः प्रणीतः तत्र स लिखति कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः कलिलावस्थायां विश्वोन्मेषदशायां देशिकवर्यस्य यावान् प्रसरः कलिलावस्थायामपि तावान्नेव भवति देशिकस्य सद्गुरोः दृष्टेः प्रसरः कारणावस्थायामपि तादृशमेव भवति और कलिलावस्थायां कारणावस्थायां विश्वस्य यदानीम् उन्मेषः भवति घटपटादि प्रपञ्चस्य संसरणं भवति उन्मेषदशायां यावत् प्रसरः भवति दृष्टिः यावत् गच्छति कलिलावस्थायां प्रपञ्चस्य अभावेपि प्रपञ्चस्य बीजरूपेण अवस्थिते सति अपि दृष्टेः प्रसरः तावान् भवति यदि कश्चित् लौकिकानां चक्षुरिन्द्रियाणां सन्निकृष्टे विषये तत्र कश्चित् संकोचः भवति यदानीं दूरं दृष्टिः प्रसरति तदानीं विकासः भवति किन्तु देशिकवर्यः अत्र देशिकवर्यः सदाशिवः नित्यमलुब्धृक्शक्तिधाम सदाशिवस्य दृष्टेः विपरिलोपः न भवति दृष्टुर्दृशेर्विपरिलोपो विद्यते अविनाशित्वात् तो प्रपञ्चे सति अपि तथैव दृष्टिः प्रपञ्चे असति अपि दृष्टिः तथैव भवति एवमेव यहापि एकां वदच्युत समस्तभव प्रवृत्तिम् आहो विमुक्तिमिति शान्ततमामवस्थां शान्ततमा अवस्था शान्त्यातीत अवस्था ईदृशी भवति यत्र प्रवृत्तेर्निरोधः भवति भवः अपुनर्भवदर्शनं ये भागवते बहुवारम् आगच्छति अपुनर्भवदर्शनं नाम यस्य पुनयस्य दर्शनेन पुनः भवः न भवति पुनः संसारः न भवति संसारे निपातः दूरतः ये संसारेव न भवति संसारे निपातः कुतस्मात् स्यात् तो तत्र एकां वतच्युत समस्तभव प्रवृत्तिम् आहो विमुक्तिमिति शान्ततमाम् अवस्थाम् ईदृशीम् अवस्थां शान्ततमां यद्वा शान्त्यातीतकला रूपिणी अवस्था इति नाम उच्यते
आगमशास्त्रेषु प्रलयिनीम् अपरामवस्थां संसारिणीमिति वदन्ति तवैव सन्तः। तवैव अवस्था यत्र पुनः भव इत्यस्य प्ररोहः न भवति, संसारस्य पुनः यत्र प्रसरः न भवति, सापि तवैव अवस्था। और यस्मिन् अवस्थायां स्थिति उद्भव प्रलयिनी अपराया अवस्था भवति, ये परावस्था भवति यत्र संसारः नैव विद्यते। अपरावस्था भवति यत्र सृष्टिरपि भवति, स्थितिरपि भवति, तस्य प्रलयः अपि भवति। तो सृष्टिस्थिति लययुक्ता तदादिविशिष्टा या भवत्या अवस्था, सा अवस्था अपरा। और द्वितीया अवस्था, प्रथमा अवस्था, प्रत्युत समस्त भव प्रवृत्ति संसरणं यत्र विरमति, सा अवस्था शांत्यातीत शांत अवस्था मोक्षरूपिणी। तस्याः एव अवस्थायाः नाम मोक्ष भवति इति भक्तिशास्त्रे। अत्र तु भक्ति किमपि लिखितं, किन्तु ग्रन्थस्य उल्लेखः व्याख्यात्रेण न कृतम्। अथ इदानीं खण्डवस्तु निर्देशका आगमाः श्रुतया सिद्धान्ताः वाण्यो वा न शाक्तं धाम विवृण्वन्ति। तो ये जो परम शाक्त धाम यस्य उल्लेखः अत्र भवति, तत्र खण्डवस्तु निर्देशकाः आगमेभ्यः केवलं श्रुतिविषये तु प्रोक्तं त्रैगुण्यविषया वेदानि त्रैगुण्यो भवार्जुनो। केवलं त्रैगुण्यविषयान्तरवर्ती यत्किमपि विद्यते तेषामेव वेदेषु उल्लेखः वर्तते। हे अर्जुन, त्वं निस्त्रैगुण्यो भव। तो त्रैगुण्य परिचिन्न वस्तूनाम एव प्रतिपादकत्वं श्रुतेः अर्थात शब्दराशेः विद्यते। तो खंड वस्तु निर्देशका आगमा, आगम शास्त्रे भी संपूर्णम आसमन्तात् किमपि न लिखितं वर्तते। श्रुतयः अपि एवमेव सिद्धानां वाण्यो वा न शाक्तं धाम विरण्वन्ति। सिद्धानां वाणीः तत्र उक्तं विज्ञातारं वा अरेकेन विजानीयात्। ये विज्ञातारः भवन्ति, विज्ञाता विज्ञानेन ज्ञायते तत्तु सर्वेभ्यः ज्ञातुं शक्यते, किन्तु विज्ञातारं कः येन उपायेन जानीयात्। विज्ञानेन विज्ञानेन सर्वं ज्ञायते, तत्तद् विज्ञानं केन जानीयात्, तदैव विज्ञातारं कोऽपि न जानाति। एवमेव शाक्तं धाम यत्किमपि श्रुतिस्मृतिइतिहासपुराणादिभ्यः शाक्तधाम अधिगन्तुं न शक्यते। अधिगन्तुं शक्यते बुद्धिः, तत्र बुद्ध्यादौ तस्य निरूपणं तस्य शक्यते, तस्य भावयितुं शक्यते, किन्तु साक्षात् शाक्तं धाम यावत् तस्मिन् न प्रविष्टः, यावत् भगवत्या नानुगृहीतः, तावत् द्रष्टुं न शक्यते। अथ इदानीं खण्डवस्तु निर्देशका आगमाः सिद्धानां वाण्यो वा न शाक्तं धामं विवृण्वन्ति। योगविधिरपि योगदर्शनोक्तो नात्र बहुपकरोति, तस्य संसूचनमुखेन शक्तिं स्तौति। न श्रुतिर्न च गिरो न चागमाः न श्रुतिर्न च गिरो न चागमाः खण्डवस्तु विनिवेशिताशयाः खण्डवस्तु विनिवेशिताशयाः त्वां नयन्ति परमेशिते मखाः। त्वां नयन्ति परमेशिते मखाः। ये सदरे कथ्यताम्। यागयोगविधयश्च नेतृषिम्। हे भगवती, न तु श्रुतिः वेदवाक्यं, न तु गिरो न चागमः। श्रुति गिराः न त आगमशास्त्रं त्वां कार्ष्टेन त्वां निरूपयन्ति, यतो हि ते खण्डवस्तु विनिवेशिताशयाः। तेषाम् आशयः कश्चित् खण्डविशेषे वर्तते। भगवती सर्वरूपमयी देवी, सर्वं देवीमयं जगत्। तो सर्वरूपायाः प्रसंविदाकारतया एव अनुभवः भवितुम् अर्हति। तस्य निरूपणं वचोभिः और कथमपि अन्यत् केनापि उपायेन तस्याः निरूपणं न शक्यते। अतएव उक्तं न श्रुति न गिरो, श्रुतिर्न च गिरो न चागमाः, यतो हि ते खण्ड वस्तु विनिवेशिताशयाः। तेषाम् आशयः काष्ठेन प्रतिपादने असमर्थः। अतएव ते त्वां नयन्ति परमेशिते मखा। यज्ञयागमखादीनां तु कथा एव दूरता। उपनिषद्भागः आगमस्य साक्षात् आगमशास्त्रं भवति। ब्रह्मकाण्ड परिशेषः ब्रह्मकाण्डे उपनिषद्भागे यत् लिखितं तस्य प्रक्रियाशास्त्रं भवति आगमशास्त्रं, तन्त्रशास्त्रं। तत्तेनापि
भगवत्याः कास्मिन् निरूपणं न शक्यते और द्वितीयः यद् भगवत्याः यज्ञयागादिभिरपि भगवत्याः निरूपणम् आसमन्ततः न शक्यते। अत एव भगवत्याः कृपया भगवती यदानीं पूर्वोक्तश्लोके त्रयाणाम् अधिष्ठात्रीत्वेन स्वस्मिन् अवस्थात्रयं प्रविलाप्य और स्वयं अवस्थात्रय रूपिणी तुरीय रूपिणी भूत्वा यदानीं तुरीयातीतात्मके शिवेन अविनाभाव भाजा भवति तदानीं स्वसंविदाकारतया अवस्थितिर्भवति। यदि चिशक्ति भगवत्याः अनुगतिः न स्वीक्रियते तर्हि अस्माकमपि बौद्धादिवत् अवस्था भविष्यति। बौद्धानामपि तुरीयावस्था न भवति, सुषुप्त्यावस्था भवति। सुषुप्त्यावस्थातः व्युत्थानं यथावत् एषेषां मते बुद्धिधर्माणाम् एव संस्काराणामेव पुनः प्ररोहः भवति और आत्मा कश्चित् आत्मा तुरीय बुद्ध्यादीनां सुषुप्ति अवस्थायाः साक्षिणः कस्यचित् आत्मनः परिकल्पनायाः किं प्रयोजनम्? एवं ये महाकविना सर्वान्ते भगवत्याः पारमार्थिकं रूपमपि अत्र प्रतिपादितं। भगवत्याः पारमार्थिकरूपं विषयेण भगवत्याः तत्त्वमपि प्रतिपादितम् और तदनन्तरं भगवत्याः प्राप्त्युपायः अपि एषु एव श्लोकेषु निगृहीतं वर्तते। किन्तु अस्य अध्ययनं गुरुमुखात् एव स्यात्। चिद्गगनचन्द्रिका इति यस्य काव्ये अस्य यस्य कस्यापि वशे अस्य सम्यक् व्याख्यानं तु दूरतः अस्य अर्थावगतिः अपि भगवत्याः कृपां विना न भवितुमर्हति, तथा न भविष्यति। अत एव ये भगवत्याः आसमन्ताः अस्य अध्ययनं ये किञ्चिदेव अवशिष्टम् अस्माभिः भवता प्रतिदिनम् आगम्यते। इदानीम् अद्य एतावता विरमिष्यामः, यतोहि अस्य समयः नास्ति, विलम्बः जातः। ये श्रीकंठ भाष्यं स्वाध्यास्यामः। शोभनम जी, बॉबी जी, जी स्वामी जी ना ये अद्य ये केचन सन्ति, ये तुषार जी और ऋषभ जी, ये देहल्यां सन्ति हिमाचले एव। हिमाचले स्मुखं रामसलाही जी आगतः, रामसलाही जी सन्ति किम्? जी जी स्वामपद हाँ परमंसे स्वामचरा नमो नारायण। श्वः अष्टम्यां भवताम् आगमनं सम्भवति? जी जी स्वामपद किंचित स्वास्थ्यं तथापि आगमिष्ये स्वामपद। अच्छा, अपराह्ने कमपि छात्रं सहैव आनीयताम्। जी स्वामपद जी। अच्छा, शोभनम्। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमात्मा वासिने। हरि नारायण।